सर्वेभ्यः नमस्काराः। शब्द धातु रूप अध्ययन कक्षायां सर्वेषां स्वागतम्। अद्य अस्माकं अध्ययनवर्गस्य अन्तिमकक्षा इति वदामः। इत्युक्ते अन्तिमकक्षा इत्युक्ते अस्माकं समारम्भः इत्युक्ते तत्र समारम्भः इति नास्ति, सम्यक् रीत्या आरम्भः भवतु इत्येव अस्माकं चिन्तनम् अस्ति। समारम्भकार्यक्रमे अस्मिन् मुख्य अतिथयः श्री डॉक्टर नंदन राव भट्ट महोदयाः विशेषरूपेण आगतवन्तः। तेभ्यः नमस्काररूप स्वागतं व्याहरामि। इदानीं कार्यक्रमस्य शुभारम्भं वसुधा करोति। वसुधा कृपया प्रार्थना श्लोकम् उक्त्वा आरम्भं करोतु इति प्रार्थये। गुरुरेव गतिः गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं सदा। कुर्वे सेवाञ्च कायेन, वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योऽस्मि, ह्यालयं रमते मुदा। संस्कृतिं चैव संस्कारं, विन्दते नात्र संशयः। धन्यवादाः। गुरु शब्दस्य सर्वविभक्ति रूपस्थ श्लोकम् उक्तवत्यै वसुधायै धन्यवादाः। गुरु प्रार्थनामपि कृतवती। शब्दरूपकक्षा इति तत्र अस्मान् स्मारितवती गुरु प्रार्थनया। धन्यवादाः वसुधे। इदानीम् अस्माकम् आचार्यं किरण भट्ट महोदयं प्रार्थये। तत्र छात्राणां द्वारा तत्र समर्पणं कारयतु अस्माकं मुख्य अतिथये इति प्रार्थये। सर्वेभ्यः नमस्कारः। वयं व्योमा संस्कृत पाठशाला द्वारा शब्दानाम् एवमेव धातूनाम् अध्ययनं वयं बहुभ्यः दिनेभ्यः वयं कुर्वन्तः एव स्मः। अद्य वयम् अन्तिमायां कक्षायां स्मः। एषा अन्तिमा कक्षा इति न, अध्ययनस्य कृते एषा अद्य आरभ्य अस्माकम् आरम्भः भवति इति अहं चिन्तयामि। अत्र वयं बहुभ्यः दिनेभ्यः बहून् धातून् एवमेव शब्दान् च वयं पठितवन्तः। तेषु इदानीं केचन छात्राः अत्र प्रस्तुतिं कर्तुम् इच्छन्ति। छात्रेषु प्रथमा अस्ति गोमतिः इति अस्ति। सा इदानीं पठितान् शब्दान् एवं च धातून् च सा एकवारं प्रस्तौतुम् इच्छति। गोमतिः। गोमतिः। हाँ, श्रूयते वा महोदय? आं श्रूयते, वदतु। नमस्कारः। प्रथमं धातु वदामि। आम्। वर्तमानकाले लट्लकारे बन्ध धातु वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दद्वे, वन्दे, वन्दावहे, वन्दामहे। भूतकाले लङ्लकारे अवन्दत,
अवन्देताम् अवन्दन्त अवन्दन्ताः वन्दताः अवन्देताम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि। प्रार्थनेषु लोट्लकारः वन्दताम् वन्देताम् स्व वन्देताम् वन्दध्वम् वन्दै वन्दावहै वन्दामहै। भविष्यत्काले लृट्लकारः वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते वन्दिष्यसे वन्दिष्येथे वन्दिष्यद्वे वन्दिष्ये वन्दिष्यावहे वन्दिष्यामहे। एकशब्दं वदामि वा महोदय? आम् अवश्यम्। वणिज् शब्द वदामि। जकारान्तः पुल्लिङ्गः वणिज् शब्दः वणिक् वणिजौ वणिजः। प्रथमा इति प्रथमा हे वणिक् हे वणिजौ हे वणिजः इति संबोधना। वणिजं वणिजौ वणिजः इति द्वितीया। वणिजा वणिक्भ्यां वणिक्भिः इति तृतीया। वणिजे वणिक्भ्यां वणिक्भ्यः इति चतुर्थी। वणिजः वणिक्भ्यां वणिक्भ्यः इति पंचमी। वणिजः वणिजोः वणिजाम् इति षष्ठी। वणिजी वणिजोः वणिक्षु इति सप्तमी। उत्तमम्, धन्यवादः। समीचीनम्, अस्तु, धन्यवादः। इदानीं भागीरथी जी, भागीजी इदानीं वदति। भागीजी। नमस्कारः महोदय। नमस्ते। वर्तमानकाले लट्लकारे पठति शब्द पठति पठतः पठन्ति पठसि पठतः पठत पठामि पठावः पठामः। भविष्यत्काले पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यतः पठिष्यत पठिष्यामि पठिष्यावः पठिष्यामः। भूतकाले लाङ्लकारे अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठम् अपठाव अपठाम। प्रार्थनेषु लोट्लकारः पठतु पठतात् पठताम् पठन्तु पठ पठतात् पठतं पठत पठानि पठाव पठाम। शब्द नदी नदी शब्द नदी शब्द ईकारान्तः स्त्रीलिङ्गः नदी शब्दः। नदी नद्यौ नद्यः इति प्रथमा। हे नदी हे नद्यौ हे नद्यः इति संबोधना। नदीं नद्यौ नदीः इति द्वितीया। नद्या नदीभ्यां नदीभिः इति तृतीया। नद्यै नदीभ्यां नदीभ्यः इति चतुर्थी। नद्याः नदीभ्यां नदीभ्यः इति पंचमी। नद्याः नद्योः नदीनाम् इति षष्ठी। नद्यां नद्योः नदीषु इति सप्तमी। उत्तमं, समीचीनं, धन्यवादः धन्यवादः धन्यवादः। सुनीता जी वदति वा इदानीं? सुनीता जी। महोदय श्रूयते वा? आं श्रूयते, वदतु। सुनीता जी। भवती शब्दं वदामि महोदय। हाँ, वदतु। भवती
भवति ईकारान्तः स्त्रीलिङ्गः भवति शब्दः भवति भवत्यौ भवत्यः इति प्रथमा हे भवति हे भवत्यौ हे भवत्यः इति संबोधना भवतीं भवत्यौ भवतीः इति द्वितीया भवत्या भवतीभ्यां भवतीभिः इति तृतीया भवत्यै भवतीभ्यां भवतीभ्यः इति चतुर्थी भवत्याः भवतीभ्यां भवतीभ्यः इति पञ्चमी भवत्याः भवत्योः भवतीनाम् इति षष्ठी भवत्यां भवत्योः भवतीषु इति सप्तमी। समीचीनम्। एकं धातुं वदति वा? कमपि एकं धातुं? प्रयत्नं करोमि महोदय। अवश्यम्। गच्छति गच्छतः गच्छन्ति गच्छसि गच्छतः गच्छता गच्छामि गच्छावः गच्छामः। उत्तमम्। आत्मनेपदी धातुः अपि वदामः महोदय। आम्, गच्छति इत्यस्य एव लट् लकारे लोट् लकारे लङ् लकारे विधिलिङ् लकारे एवं वदतु। अगच्छत् अगच्छताम् अगच्छन् अगच्छत् अगच्छताम् अगच्छन् अगच्छन्। I'm not confident महोदय। अगच्छः अगच्छः अगच्छताम् अगच्छताम् अगच्छथ अगच्छम् अगच्छाम् अगच्छम् अगच्छाव अगच्छाम। उत्तमं, समीचीनम्। इदानीं कुन्दन वदति वा? कुन्दन् कुन्दन पुंलिंग राम शब्दः रामः रामो रामाः इति प्रथमा ए रामो ए रामाः इति संबोधनं रामं रामो रामान् इति द्वितीया रामेण रामाभ्यां रामैः इति तृतीया रामाय रामाभ्यां रामेभ्यः इति चतुर्थी रामात् रामाभ्यां रामेभ्यः इति पञ्चमी रामस्य रामयोः रामानाम् इति षष्ठी रामे रामयोः रामेषु इति सप्तमी। धातुं कमपि एकं धातुं वदति वा? आं महोदय। चतुर्षु लकारेषु वदतु। चोरयति चोरयतः चोरयन्ति चोरयसि चोरयतः चोरयथा चोरयामि चोरयावः चोरयामः। चोरयते चोरयेते चोरयन्ते चोरयेसे चोरयेते चोरध्वे चोरये चोरयावहे चोरयामहे। ताड़यति ताड़यतः ताड़यन्ति ताड़यसि ताड़यतः ताड़यथा ताड़यामि ताड़यामः ताड़यामि ताड़यावः ताड़यामः। ताड्यते ताड्येते ताडयन्ते त्याद्यसे थाद्येथे त्याद्ये थाद्येध्वे तादये तादयावहे तादयामहे। उत्तमं, समीचीनम्। अन्तिमः गुहान् अस्ति। गुहान् अन्तिमः अस्ति। हरीश महोदय। वदतु महोदय। हरीश महोदय। गुहान् हरीश महोदय। हरि ओम्। प्रायशः न श्रूयते इति भासते महोदय। न श्रूयते गुहान्। प्रगुणम् आह्वयामः। प्रगुणः
राम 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 महोदय। राम राम राम। एकं शब्दम् एवं च एकं धातुं चतुर्षु लकारेषु वदतु। आं महोदय। अहं श्री ईकारान्तः स्त्रीलिङ्गः श्री शब्दः श्रीः श्रियौ श्रियः इति प्रथमा, हे श्रीः हे श्रियौ हे श्रियः इति संबोधना, श्रियं श्रियौ श्रियः इति द्वितीया, श्रिया श्रीभ्यां श्रीभिः इति तृतीया, श्रियै श्रिये श्रीभ्यां श्रीभ्यः इति चतुर्थी, श्रियः श्रियाः श्रियः श्रीभ्यां श्रीभ्यः इति पंचमी, श्रियाः श्रियः श्रियोः श्रीणां श्रियाम् इति षष्ठी, श्रियां श्रियोः श्रीषु इति सप्तमी। उत्तमम्। परस्मैपदी वर्तमानकाले लट्लकारः अस् भुवि अस्ति, अस्ति स्तः सन्ति, असि स्तः स्थ, अस्मि स्वः स्मः, अस्तु स्तात् स्तां सन्तु, एधि स्थात् स्तं स्त, असानि असानि असाव असाम। भविष्यत्काले भविष्यति भविष्यति भविष्यतः भविष्यन्ति, भविष्यसि भविष्यथः भविष्यथ, भविष्यामि भविष्यावः भविष्यामः। विधिलिङ्ग् लकारे भवेत्। लङ् लकारे अभवत् अभवत् अभवताम् अभवन् अभवः अभवतम् अभवत अभवानि अभवाव अभवाम अभवम् अभवाव अभवम। समीचीनम्, उत्तमम्। धन्यवादः। इतोपि बहवः वक्तुम् उत्सुकाः सन्ति, किन्तु समयाभावात् वयम् अत्रैव समापयामः, नाम तेषाम् अवकाशम् अत्रैव वयं समापयामः, कार्यक्रमम् अग्रे सारयामः। धन्यवादाः। इदानीं मुख्य अतिथिपरिचयं कर्तुम् अहम् आत्मानं धन्यं मन्ये। अस्माकं मध्ये राष्ट्रीयसंस्कृतविश्वविद्यालयस्य प्राध्यापकः श्रीमान् डॉक्टर नन्दनराव भट्टमहोदयः अद्य मुख्यातिथिपदम् अलङ्कुर्वाणः राराजते। तत्र राष्ट्रीयसंस्कृतविश्वविद्यालये ते उपप्राध्यापकरूपेण कार्यं निर्वहन्तः सन्ति। व्याकरणशास्त्रे कृतभूरि परिश्रमाः एते विद्यावारिधि पदवीं प्राप्य नैकेषु विषयेषु छात्रान् बोधयन्ति। इदानीम् एतेषां विशेषः किम् अस्ति इत्युक्ते, ते सर्वे तत्र जीवने किं कुर्वन्ति, शैक्षणिकक्षेत्रे यदि उन्नतपदवी प्राप्तव्या चेत् विद्यावारिधि पदवीं प्राप्तुं प्रयत्नं कुर्वन्ति सर्वे। एकं विद्यावारिधि पदवीं प्राप्य ते सर्वे इदानीं समाप्तम् अस्माकम् अध्ययनम् इति चिन्तयन्ति। परन्तु एते महाशयाः तत्र एकस्मिन् विषये विद्यावारिधि पदवीं तत्र प्राप्य अध्ययने निरताः, अध्यापने निरताः। तत्र द्वितीय पुराण इतिहास विषये अपि इदानीं विद्यावारिधि पदवीं भगवत्सङ्कल्पेन गुरुकृपया च प्राप्नोमि इति धिया ते प्रविष्टवन्तः, प्रयत्नं कुर्वन्तः सन्ति। एतादृशजनाः अतीव विरलाः। अपि च ते संस्कृतप्रचारकार्येपि निरताः। संस्कृतभारती आन्ध्रराज्यस्य कार्यदर्शिनः ते सन्ति। अनन्तरम् अस्माकम् आह्वानं
अङ्गीकृत्य व्योमसंस्कृत पाठशालायामपि आगत्य अस्माकम् उत्साहं वर्धयितुम् आगतवन्तः तेषां स्वागतं व्याहृत्य कृपया अस्मान् उद्दिश्य शब्दधातुरूपाणाम् अध्ययनस्य महत्त्वम् इति विषयं तत्र छात्रेभ्यः एते विषयाः आरम्भस्तरे मूलभूताः विषयाः इति विषयम् अधिकृत्य उद्बोधयन्तु इति प्रार्थये। पुनः पुनः स्वागतं व्याहृत्य नमस्कारम् अपि व्याहरामि। नमो नमः। महोदय मम शब्दः श्रूयते वा? श्रूयते महोदय। धन्यवादः धन्यवादः। मम परिचयं ये कृतवन्तः तेभ्यः अध्यापक महोदयाय उत्साहिने किरणभट्टाय तथैव ये इदानीम् अत्र उपस्थिताः सन्ति एतस्मिन् पाठ्यक्रमे स्थित्वा शब्दानां धातूनां च अध्ययनं कृतवन्तः तेभ्यः सर्वेभ्यः अपि मत्पक्षतः नमस्काराः। विशेषतया व्योम पाठशाला व्यवस्थायाः निर्वाहकेभ्यः विशेषतया धन्यवादाः। तथैव इदानीं ये अत्र पाठशालायां भागं स्वीकृतवन्तः तेभ्यः सर्वेभ्यः अपि छात्रेभ्यः अभिनन्दनानि। अत्र केचन छात्राः शब्दरूपाणि धातुरूपाणि च श्रावितवन्तः। अत्यंत मोदः जायते, महान् सन्तोषः। कतिपय निमेषेषु शब्दरूपाणां धातुरूपाणां च आवश्यकता का, एतेषां मूलं किम् इति विषये अहं द्वित्रान् अंशान् उपस्थापयामि। यथा अहं ज्ञातवान् अत्र किञ्चित् लघुवयस्काः अपि सन्ति, मध्यवयस्काः अपि सन्ति, ज्येष्ठाः अपि सन्ति। सर्वान् अहं मनसि निधाय एतानि वचनानि उपस्थापयामि। बालाः ये सन्ति इत्युक्ते 16 वर्षेभ्यः पूर्वतनाः, हैस्कूल् पठन्ति अथवा ततः पूर्वतनाः ये सन्ति तेषां कृते कण्ठस्थीकरणं यथावत् करणम् अत्युत्तम उपायः। तेषां धारणाशक्तिः काचन भवति। 20-22 वर्षाणाम् अनन्तरं कण्ठस्थीकरणशक्तिः नश्यति। अतः ततः पूर्वमेव कण्ठस्थीकरणं यदस्ति तदस्माभिः कष्टं चेदपि करणीयम्। यथा इदानीं रामः रामौ रामाः, श्रीः श्रियौ श्रियः इत्यादि शब्दान् भवन्तः क्रमशः उपस्थापनं कृतवन्तः, उक्तवन्तः। तथैव कण्ठस्थीकरणं करणीयम्। एषः अत्युत्तमः उपायः। यद्यपि आधुनिकाः एतस्य तिरस्कारं कुर्वन्ति, किन्तु एषः उपायः अत्युत्तमः उपायः प्रायः 20 वर्षेभ्यः पूर्वम्, इत्युक्ते अप् टु 20 इयर्स् एज्। अनन्तराः किं कण्ठस्थं कर्तुं न शक्नुवन्ति वा इत्युक्ते केचन शक्नुवन्ति, किन्तु सर्वेषां तथा धारणाशक्तिः न भवति। अतः तैः अन्यविध उपायाः अपि चिन्तनीयाः भवन्ति। तादृश उपायाः के भवितुम् अर्हन्ति इत्यपि अहं किञ्चिदिव भवतां कृते वक्तुं प्रयत्नं करोमि। तथापि केचन ज्येष्ठाः भवन्ति, 50 वर्षाणाम् अपेक्षया ज्येष्ठाः, above 50 years। तेपि कतिपय उपायानाम् आधारेण कण्ठस्थीकरणम् अथवा ज्ञापनं कर्तुं शक्नुवन्ति। ते रामः रामौ रामाः, रामं रामौ रामान् इति आरम्भं कुर्वन्ति चेत् कदाचित् पारं गन्तुं कष्टम् अनुभवन्ति। अतः
तादृशाः अपि उपायान् काञ्चन आश्रित्य धारणां कर्तुं शक्नुवन्ति इति विचारः। इदानीम् अहं शब्दरूपाणां तथा धातुरूपाणां मूलं किम् इति विषये भवतां कृते किञ्चिदिव परिचयं दातुम् अहं प्रयत्नं करोमि। भगवान् पाणिनिः संस्कृतव्याकरणे मेरुतुल्यः, इत्युक्ते तस्य अपेक्षया उन्नतः उत्कृष्टः वैयाकरणः नास्ति। सः कतिपय अंशान् मनसि निधाय व्याकरणशास्त्रस्य रचनां कृतवान्। सः कथं व्याकरणशास्त्रं रचितवान् इत्युक्ते सः प्रधानतया अंशद्वयं स्वीकृतवान्। समग्रः शब्दप्रपञ्चः यः अस्ति, शब्दाः इत्युक्ते पदानि इति वक्तुं शक्नुमः। यत् वयम् उच्चारणं कुर्मः अर्थं ज्ञापयितुं यानि पदानि वयम् उच्चारयामः तानि सर्वाणि अपि राशीकृत्वा सः एकं कार्यं कृतवान्। सर्वे अपि शब्दाः द्विविधाः एव इति तस्य निर्णयः, नाम भागद्वयं कृतवान्। अस्माकं वाक्यरचनां यदा पश्यामः कर्तृपदं, कर्मपदं, क्रियापदम् इत्यादिकं वयं वदामः। नौन्, वेर्ब्, अड्जेक्टिव्, एड्वर्ब् इत्यादि पारिभाषिकपदानि आङ्ग्लभाषायां सन्ति। तथैव कर्ता, कर्म, क्रिया इत्यादि विचारान् वयं वाक्यविश्लेषणसन्दर्भे वदामः। ततः पूर्वं ज्ञातव्यः विषयः अस्ति, सर्वेऽपि शब्दाः द्विविधाः एव। तिङन्ताः, सुबन्ताः इति। तिङन्तशब्दाः, सुबन्तशब्दाः। तिङन्तशब्दाः इत्युक्ते क्रियापदानि इति सामान्यतः वयं वक्तुं शक्नुमः। क्रियापदानि, क्रियापदभिन्नानि इत्युक्ते तिङन्तभिन्नानि। सः क्रियापदम् इति प्रयोगं न कृतवान्, तिङन्ताः इति। तिङन्तभिन्नाः सर्वे अपि शब्दाः सुबन्ताः। सर्वे अपि शब्दाः। एषः शब्दः तिङन्तः नास्ति इत्युक्ते अवश्यं सुबन्तः एव। अतः तिङन्ताः, सुबन्ताः इति शब्दान् द्विधा विभागं कृतवान् इति प्रथमः विषयः। अहं सुबन्तानां विषये प्रथमं किञ्चित् उक्त्वा अनन्तरं तिङन्तानां विषये किञ्चित् वदामि। यदि मया समयस्य अतिक्रमः क्रियते कृपया निर्वाहकाः सूचयन्तु, विना क्लेशं सूचयन्तु कृपया। अत्र तिङन्तानां स्वभावः कः इत्युक्ते तिङन्ताः लिङ्गसहिताः। लिङ्गम् इति वदामः, लिङ्गं, वचनं, विभक्तिः इति त्रिविधलक्षणानि भवन्ति। लिङ्गं, वचनं, विभक्तिः। क्रियापदे किं भवति? वचनं भवति, लिङ्गं न भवति, विभक्तिः अपि न भवति। प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः इति तत्र व्यवस्था अस्ति। तत्र लिङ्गं विभक्तिः नास्ति। वचनं सुबन्ते अपि अस्ति, तिङन्ते अपि अस्ति। इदानीम् अस्माकं महान् क्लेशः संस्कृतभाषायां कः इत्युक्ते सामान्यजनम् आरभ्य महापण्डितपर्यन्तं, पाणिनिपर्यन्तम् अपि लिङ्गविषये सर्वेषां भ्रमः। किं लिङ्गं, किं लिङ्गं? पुल्लिङ्गं वा? रामः इत्युक्ते पुल्लिङ्गं। शिरः अकारान्तः पुल्लिङ्गः,
शिरः इति वदति चेत् न न न न न नपुंसकलिङ्गशब्दः इति वदति। भोः रामः इव शिरः अस्ति, किमर्थम् एवं भेदः? अस्तु, अग्निः पुल्लिङ्गं वा स्त्रीलिङ्गं वा? भोः अग्निः पुल्लिङ्गशब्दः, मतिः अथवा गतिः तिथिः एते भोः एते शब्दाः स्त्रीलिङ्गशब्दाः इति वदति। भोः कुत्र स्त्रीलिङ्गस्य प्रयोगः, कुत्र पुल्लिङ्गप्रयोगः, कुत्र नपुंसकलिङ्गम् इति सर्वदा सर्वेषां क्लेशः। केचन शब्दाः तथा सन्ति, पुल्लिङ्गे अपि सन्ति स्त्रीलिङ्गे अपि सन्ति। केचन शब्दाः त्रिषु अपि लिङ्गेषु सन्ति। कुत्र कस्य प्रयोगः करणीयः इति सर्वदा भ्रमः। किमर्थम् एवं? संस्कृतभाषा उत्कृष्टभाषा, उन्नता भाषा। पाणिनिः सर्वस्यापि उपायान् कृत्वा दत्तवान्, सूत्ररूपेण उपायान् उक्तवान्, किन्तु लिङ्गविषये किमर्थं नोक्तवान्? अस्तु, पाणिनिः न कृतवान्, अन्ये बहवः आसन् किल। पतञ्जलिः आसीत्, कात्यायनः आसीत्, नागेशभट्टः आसीत्, भट्टोजीदीक्षितः आसीत्, बहवः अभवन् किल। ते सर्वे किमर्थम् अस्माकं कृते उपायान् न दत्तवन्तः इति प्राथमिकः प्रश्नः अवश्यमेव आगच्छति। स्थानिकभाषासु एषा समस्या नास्ति। हिन्दीभाषां स्वीकुर्मः चेत् कश्चन क्लेशः अस्ति। तत्र स्त्रीलिङ्गम् अस्ति, पुल्लिङ्गम् अस्ति, नपुंसकलिङ्गं नास्ति। अतः किञ्चित् कष्टम्। अतः दाक्षिणात्याः वयं पानी आ रही है इति वदामः। कोऽपि देहली जनः एतत् श्रुत्वा हसति, ए पानी आ रहा है इति वक्तव्यं। किमर्थम् आ रही है इति वदति इति सः हसति। किन्तु दक्षिणजनानां कृते पानी इत्युक्ते ईकारः, ईकारशब्दाः सर्वे, ईकारान्तशब्दाः सर्वे स्त्रीलिङ्गशब्दाः इति अस्माकं चिन्तनम्। अतः वयं कुत्र स्त्रीलिङ्गस्य प्रयोगः हिंदी मध्ये करणीयः, कुत्र पुल्लिङ्गशब्दप्रयोगः इति न जानीमः। अस्तु, तत्र तु अभ्यासवशात् कथञ्चित् चलति। दाक्षिणात्यभाषासु कन्नड, तमिळु, तेलुगु, मलयाळम् एतासु भाषासु कोऽपि क्लेशः नास्ति, बहु सुलभः। लिङ्गं ज्ञातुम् अत्यन्त सुलभः उपायः अस्ति। यदि पुरुषवाचकशब्दः पुल्लिङ्गः, पुल्लिङ्गं, स्त्रीवाचकशब्दाः सर्वेपि स्त्रीलिङ्गं, तद् भिन्नम् इत्युक्ते जडपदार्थाः वा भवन्तु, वृक्षादयः भवन्तु, स्त्रीपुरुष भिन्नशब्दाः सर्वे नपुंसकलिङ्गे। अतः बहु सुलभः विचारः। किन्तु संस्कृते तथा नास्ति। संस्कृते एकं वस्तु वक्तुं कदाचित् पुल्लिङ्गशब्दः उच्यते, कदाचित् नपुंसकलिङ्गशब्दः उच्यते। उदाहरणार्थं देवालयः पुल्लिङ्गशब्दः, मन्दिरं स एव देवालयः, मन्दिरं नपुंसकलिङ्गशब्दः। एवं सर्वत्र भ्रमः, सर्वत्र भ्रान्तिः, सर्वत्र कष्टं। किमर्थम् एवम् इति विषये अस्माभिः प्रथमविषयः ज्ञातव्यः। अत्र पश्यन्तु, मम समीपे लेखनी अस्ति, दण्डः न लेखनी, लेखन उपयोग लेखनी अस्ति। अत्र लेखनी इति अहं यत् वदामि, लेखनी इति तत् पदं, भवन्तः एतत् जानन्ति, पदं, वर्ड, शब्दः, पदम्। अत्र मम हस्ते यदस्ति तत् पदार्थः इति उच्यते। अहं यत् वदामि तत् पदम्, एषः पदार्थः, नाम पदस्य अर्थः, वस्तु। पुस्तकम् इति वदामि चेत् पुस्तकम् इति अक्षरत्रयं यद् वदामि तत् अस्ति, पुस्तकं किमस्ति, पदमस्ति। मम हस्ते यदस्ति तत् किमस्ति, पदार्थः। वस्त्रं, वस्त्रम् इति
अक्षरद्वयस्य पदम् यदस्ति तत् पदं पदार्थः एतत् मम कंठे यदस्ति तत् वस्त्रं पदं पदार्थः स्थानिकभाषासु लौकिकभाषासु पदार्थम् अनुसृत्य लिङ्गव्यवस्था अस्ति पदार्थः इत्युक्ते ज्ञातः किल पदस्य अर्थः वस्तु इदानीं गणेशः पुरुषः अतः पुल्लिङ्गं गौरी स्त्रीलिङ्गं वृक्षः नपुंसकलिङ्गम् इति व्यवस्था अस्ति स्थानिकभाषासु संस्कृतेतरभाषासु इत्युक्ते पदार्थं दृष्ट्वा लिङ्गव्यवस्था किन्तु संस्कृते पदार्थं दृष्ट्वा लिङ्गव्यवस्था नास्ति लिङ्गव्यवस्था पदम् अनुसृत्य अस्ति पदम् अनुसृत्य पदानामेव लिङ्गं पदार्थस्य किमपि नास्ति अतः मन्दिरम् इति नपुंसकलिङ्गे भवति मन्दिरम् इति पदस्य कृते लिङ्गं देवालयः इति आलयशब्दस्य कृते लिङ्गम् अतः पदार्थम् अनुसृत्य लिङ्गव्यवस्था संस्कृते नास्ति पदस्य कृते एव लिङ्गं पदार्थस्य कृते लिङ्गं नास्ति एषः मौलिकः प्रधानः विषयः एतदेव डिफरेन्स् बिट्वीन् लोकल् लैंग्वेजेस् एंड संस्कृतम् एतत् प्रथमं भवन्तः जानन्तु द्वितीयः अंशः अस्ति अस्माकं दृष्ट्या लिङ्गम् इत्युक्ते पुरुषः स्त्री अनन्तरं पुरुष स्त्री भिन्नं नपुंसकम् इति लोके यत् वदामः एषः पुरुषः एषा स्त्री महिला वृक्षः इति यत् वदामः पुरुषरूपेण अस्ति चेत् पुरुषः इत्युक्ते मेल् इति वदन्ति किल इंग्लिश् मध्ये मेल् फीमेल् अस्ति चेत् स्त्री तद्वयमपि नास्ति चेत् नपुंसकम् इति अस्माकं चिन्तनं किन्तु व्याकरणे यत् स्त्रीलिङ्गं पुल्लिङ्गं नपुंसकलिङ्गम् इति भवन्तः वदन्ति किल अकारान्तः पुल्लिङ्गः रामशब्दः इति अथवा ईकारान्तः स्त्रीलिङ्गः नदीशब्दः इति वदन्ति खलु अत्र स्त्री इत्युक्ते महिला इति अर्थः नास्ति अत्र पुरुषः पुल्लिङ्गः इत्युक्ते पुरुषः इति अर्थः नास्ति एतत् पारिभाषिकपदं स्त्रीलिङ्गं पुल्लिङ्गं नपुंसकलिङ्गम् इति पारिभाषिकपदम् एतत् व्याकरणस्य टेक्निकल टर्मिनालजी एतत् स्त्री विषये मेल फीमेल विषये न वदति एतत् टेक्निकल टर्मिनालजी अस्ति तेन कारणेन वयं सदा वयं चिन्तयामः स्त्रीलिङ्गम् इत्युक्ते स्त्री विषये वदति पुल्लिङ्गम् इत्युक्ते पुरुषः मेल इति चिन्तयामः मेल फीमेल विषयः अत्र नास्ति अत्र एतत् टेक्निकल टर्मिनालजी अस्ति अतः स्त्रीलिङ्गं पुरुषलिङ्गम् इति एतत् पारिभाषिकपदम् इति द्वितीयः अंशः ज्ञातव्यः एतत् फंडामेंटल अस्ति क्रियापदानां कृते तु लिङ्गव्यवस्था एव नास्ति गतवान् गतवती इति भूतकाले वयं प्रयोगं कुर्मः क्रियार्थे बालिका गतवती बालिका ह्यः गतवती रमेशः ह्यः गतवान् अत्र लिङ्गम् अस्ति खलु इति भवतां प्रश्नः कदाचित् स्यात् किन्तु गतवान् गतवती एते सर्वेपि शब्दाः सुबन्ते भवन्ति किमर्थं तिङन्तं नास्ति चेत् सर्वमपि सुबन्तम् एवं किल व्यवस्था अतः तत् तिङन्तं तु नास्ति प्रथमपुरुष मध्यमपुरुष उत्तमपुरुष इति व्यवस्थायां तद् नास्ति गतवान् इत्यादिकं किमर्थं लिङ्गभेदः अस्ति अतः सुबन्तः अतः सुबन्ते अस्ति इति चिन्तनीयम् अस्तु इदानीं
कंठस्थीकरणं करणीयमेव वा इति प्रश्नः। यत्र कुत्रापि वा भवन्तु संस्कृत अध्ययनम् इत्युक्ते सर्वेपि वदन्ति अकारान्तः पुल्लिङ्गः रामशब्दः रामः रामो रामाः। बहु जामिता भवति, बहु कष्टं, बहु दुःखं। हाईस्कूल गच्छतु, पाठशालां गच्छतु, पंडितस्य समीपं गत्वा भोः संस्कृतं पाठयतु इत्युक्ते रामशब्दं जानाति वा इति पृच्छति। तद्विना संस्कृतं नास्ति वा इति अस्माकं मनसि दुःखम् आगच्छति। कंठस्थीकरणं बहूनां कृते कष्टं, दुःखं। तथापि सर्वे पृच्छन्ति शब्दं जानाति वा, गौरी शब्दं जानाति वा, गुरुशब्दं जानाति वा इति खलु। अत्रापि केचन उपायाः सन्ति। शब्दज्ञानं विना इत्युक्ते कंठस्थीकरणं विना अपि भाषां ज्ञातुं शक्नुमः। किन्तु भवताम् इदानीन्तनकक्षा शब्दबोधनकक्षा, अतः मया सम्भाषणविषये न वक्तव्यं, शब्दधातुविषये एव वक्तव्यम्। अत्र अहं द्वित्रान् सुलभ उपायान् वदामि। एते सुलभाः उपायाः बालकानां कृते न। बालाः रामः रामौ रामाः एवं क्रमेणैव कंठस्थं कुर्युः। किमर्थं? तेषां धारणाशक्तिः अस्ति, कंठस्थं कर्तुं शक्नुवन्ति। अतः बालकैः तथा करणीयं। ये ज्येष्ठाः सन्ति 25 इयर्स् 30 40 एवं सन्ति किल, तेषां कृते अहं लघु द्वित्रान् उपायान् वदामि। प्रयत्नं कुर्वन्तु। तथा कुर्वन्ति चेत् लाभः भवति चेत् सन्तोषः, लाभः न भवति चेत् इदानीं यथा पठन्ति तथैव कुर्वन्तु। इदानीं रामशब्दः अष्टविभक्तयः किल, सम्बोधनापि मेलयित्वा अष्टविभक्तयः सन्ति। 8 into 3 इत्युक्ते 24 रूपाणि अस्माभिः पठनीयानि। अत्र एकं सुलभम् उपायं वदामि। भवन्तः प्रथमाविभक्ति एकवचन, द्विवचन, बहुवचनम् एवं पठन्ति किल, रामः रामौ रामाः। भवन्तः एतत् किञ्चित् पार्श्वे स्थापयित्वा एकवचनानि सर्वाणि एकवारं पठन्तु। रामः, हे राम, रामं, रामेण, रामाय, रामात्, रामस्य, रामे एवं पठन्तु। 8 रूपाणि अभवन्। अत्रापि हे रामः इत्यत्र विसर्गः न भवति सम्बोधनविभक्तिमध्ये। हे राम तावदेव भवतु। 8 रूपाणि स्वीकुर्वन्तु। इदानीं द्विवचनानि स्वीकुर्वन्तु। तत्र पश्यन्तु, रामौ, हे रामौ, रामौ। रामौ इति एकं जानाति चेत् विभक्तित्रयं जानाति भवान्। अनन्तरं रामाभ्यां रामाभ्यां रामाभ्यां, तृतीया चतुर्थी पंचमी। अनन्तरं रामयोः रामयोः, षष्ठी द्विवचनं, सप्तमी द्विवचनम्। इत्युक्ते भवन्तः द्विवचने केवलं रूपत्रयं जानन्ति चेत् कार्यं समाप्तम्। 8 + 3 कति अभवन्? 11 रूपाणि अभवन् किल। इदानीं केवलं बहुवचनरूपाणि स्वीकुर्वन्तु। रामाः इति किल, हे रामाः। सम्बोधनमध्येपि तथैव, इत्युक्ते एकं रूपं। रामान्, रामैः, रामेभ्यः, रामेभ्यः, रामाणां, रामेषु। अत्र कति रूपाणि अभवन्? रामः, रामान्, रामेण, अनन्तरं रामेभ्यः, रामाणां, रामेषु। 6 रूपाणि। 11 + 6 17 रूपाणि जानन्ति चेत् शब्दस्य कंठस्थम् अभवत् किल। अन्यथा 24 रूपाणि भवद्भिः पठनीयानि। इत्युक्ते 7 रूपाणां न्यूनता अभवत्। इदानीं विभक्तिविषये अपि भवतां स्पष्टज्ञानं भवति, कुत्र समानरूपाणि सन्ति इति। प्रथमा संबोधना, अनन्तरं द्वितीया। तत्र द्विवचने बहुवचने समानरूपाणि सन्ति, क्षम्यतां द्विवचने। अतः भवतां कृते सुलभतया शब्दज्ञानं भवति।
एतदेव पैटर्न एवमेव सर्वत्र इत्युक्ते सर्वशब्देषु सर्वेषु शब्देषु भवति। परिशब्दं स्वीकुर्वन्तु, एवमेव भवन्तः 17 रूपाणि जानन्ति चेत् समाप्तम्। सर्वत्रापि द्विवचने केवलं रूपत्रयं जानाति चेत् द्विवचनानि सर्वाणि ज्ञातानि भवन्ति। सर्वत्र इत्युक्ते प्रथमा संबोधना द्वितीया समानरूपाणि, तृतीया चतुर्थी पंचमी समानरूपाणि, षष्ठी सप्तमी समानरूपम्। एवं हलन्तशब्दान् वा स्वीकुर्वन्तु अथवा अजन्तशब्दान् वा स्वीकुर्वन्तु, सुलभतया कण्ठस्थं भवति इति एकः विचारः। द्वितीयः एकः उपायः अस्ति। अकारान्तशब्दः ज्ञातः। भोः गृहे यान् पदार्थान् भवन्तः पश्यन्ति तत्र सर्वत्र संस्कृतशब्दः एषः इति चिन्तयित्वा भवन्तः शब्दरूपनिर्माणं कुर्वन्तु। रामः रामौ रामाः। तमिळ् मध्ये मरम् इति शब्दः अस्ति। मरम्। फलं फले फलानि जानाति वा? मरं मरे मराणि इति वदतु, कोऽपि क्लेशः नास्ति। अभ्यासार्थं यत्किमपि करोतु। कन्नडजनः मर इति वदति। मर इत्युक्ते रामशब्दः इव अकारान्तशब्दः। अतः मरः मरौ मराः, मरं मरौ मरान्, मरेण मराभ्यां मरैः। एवं गृहे यद्यद् दृश्यते, यद्यत् जानन्ति तत् सर्वं भवन्तः कुर्ची इति अस्ति। कुर्ची इकारान्तः पुल्लिङ्गशब्दः कुर्ची शब्दः इति स्वीकरोतु। कुर्चिः कुर्ची, कुर्चयः, हरिः हरिहरयः वदन्तु। 5-6 दिनानि उन्मत्तः इव एवं शब्दानाम् अभ्यासं कुर्वन्ति चेत् तत्र अन्तिमे कः वर्णः अस्ति इत्येव ज्ञातव्यं। विषयः को वा भवतु, तत् संस्कृतपदं वा भवतु असंस्कृतपदं वा भवतु, अभ्यासं कुर्वन्तु। सुलभतया भवन्तः पण्डिताः भवन्तु। एवं सुलभतया सुबन्तानां परिचयः भवति। अस्तु, तिङन्तानां विषये गच्छामि, यतोहि समयः अधिकः मया न स्वीकरणीयः। तिङन्ते अभ्यासः किञ्चित् कष्टम् इति अस्माकं चिन्तनमस्ति। एतदर्थं ये बालाः न सन्ति, इत्युक्ते अबौ 20, तैः धातूनां विभागः कथं कृतः इत्यादि विषये किञ्चित् ज्ञानमस्ति चेत् कण्ठस्थीकरणं बहु सुलभं भवति। संस्कृतभारती मध्ये धातुरूपनन्दिनी इति एकं पुस्तकमस्ति। धातुरूपनन्दिनी जनार्दन हेगडे महोदयः लिखितवान्। तत्र गणव्यवस्था भवति धातूनां मध्ये। धातवः 10 प्रकारकाः सन्ति, 10 गणेषु विभक्ताः सन्ति। तेषां विकरणप्रत्ययाः इति भवन्ति। अनन्तरं परस्मैपदी आत्मनेपदी इति भेदः अस्ति। एतत् सर्वं किञ्चित् जानन्ति चेत् भवन्तः सुलभतया क्रियापदेषु इत्युक्ते तिङन्तेषु अधिकारं स्थापयितुं शक्नुवन्ति। अहं यथा ज्ञातवान्, भवन्तः वर्तमानकालं, भूतकालं, भविष्यत्कालं च अत्र कण्ठस्थं कृतवन्तः इति। किन्तु लकाराः 10 लकाराः संस्कृते उच्यन्ते। भवतु नाम इत्युक्ते भूतभविष्यद्वर्तमानकालान् भवन्तः जानन्ति। तत्र किञ्चित् अध्ययनम् आवश्यकम्। तथा भवन्तः किञ्चित् पुस्तकं दृष्ट्वा अभ्यासं कुर्वन्ति चेत् सुलभतया भवन्तः क्रियापदेषु अपि किञ्चित् दार्ढ्यं साधयितुं शक्नुवन्ति। तत्र तु एकस्य गणस्य 10 लकारेषु कण्ठस्थीकरणम् अनिवार्यम्। तत्र शार्ट्कट्स् तथा कार्यं न करोति। आत्मनेपदी मध्ये 10 लकाराणां रूपाणि, परस्मैपदी मध्ये 10 लकाररूपाणि। यदि शक्यते एकैकस्यापि गणस्य प्रथमधातुः यः अस्ति तस्य 10 लकाराः कण्ठस्थीकरणीयाः।
परस्मैपदी आत्मनेपदी द्वयमपि अस्ति चेत् 20 लकाराः कण्ठस्थीकरणीयाः। तथा कुर्वन्ति चेत् प्रायः 20 तः 40 धातूनां कण्ठस्थीकरणं कुर्वन्ति चेत् बहुषु धातुषु वयम् अधिकारं स्थापयितुं शक्नुमः। अतः तत्र कः लाभः अस्ति इत्युक्ते एकस्मिन् लकारे 9 एव रूपाणि भवन्ति, किन्तु रामशब्दे 24 रूपाणि भवन्ति, किन्तु भवति भवतः भवन्ति अत्र लकारे 9 एव रूपाणि भवन्ति। अतः किञ्चित् सौविध्यमस्ति। अतः क्रियापदेषु भवन्तः सुलभतया इत्युक्ते किञ्चित् ज्ञानसहितं केवलं कण्ठस्थीकरणं न, अत्र किञ्चित् ज्ञानमपि आवश्यकं। धातुरूपनन्दिनी पुस्तकम् अत्र भवतां कृते अवश्यं सहकरोति। पुस्तकं दृष्ट्वा आदौ पठन्तु। पुस्तकं दृष्ट्वा प्रतिदिनं 5-6 धातूनाम् अभ्यासं कुर्वन्ति चेत् भवतां कृते क्लेशः न भविष्यति। तथा भवन्तः स्वयम् अधिकारं स्थापयितुं शक्नुवन्ति, गुरोः अपेक्षा नास्ति। पुस्तकं द्रष्टुं भवन्तः शक्नुवन्ति चेत् गुरोः अपेक्षा नास्ति। पञ्चाङ्गं द्रष्टुं भवन्तः स्वयं शक्नुवन्ति चेत् पण्डितस्य समीपं गत्वा मुहूर्तं कदा अस्ति, राहुकालः कदा अस्ति इति प्रष्टव्यं नास्ति किल। गृहे एव पञ्चाङ्गं दृष्ट्वा अद्य प्रातः 6 वादनतः 6:30 राहुकालः अस्ति इति वदन्ति किल ज्येष्ठाः। तथैव धातुरूपनन्दिनी पुस्तकम् अथवा रूपचन्द्रिका पुस्तकं गृहीत्वा स्वयं भवन्तः निर्णयं कर्तुं शक्नुवन्ति। अतः क्रियापदानां विषये अपि भवन्तः सामर्थ्यं साधयितुं शक्नुवन्ति। भवन्तः इदानीम् आरम्भं कृतवन्तः इति बहु सन्तोषस्य विषयः। इतोपि बहु सुबन्तशब्दाः पठनीयाः, तिङन्तशब्दाः अपि पठनीयाः, बहवः लकाराः अपि पठनीयाः सन्ति। अस्तु, भवद्भिः शुभारम्भः कृतः। वेल् बिगिन् इस् हाफ् डन् इति वदन्ति किल। उत्तमः आरम्भः कार्यस्य अर्धभागस्य कार्यं साधयति, इत्युक्ते विजयः। अतः उत्तम आरम्भः सर्वेभ्यः शुभानि भवन्तु। भवन्तः अत्र यशस्विनः भवन्तु इति अहं पुनः भवतां कृते मम अभिनन्दनानि विज्ञाप्य, ये माम् अत्र आहूतवन्तः किरणभट्टमहोदयाः तथैव व्योमा संस्थायाः ज्येष्ठाः, तेभ्यः सर्वेभ्यः मम कृतज्ञतां विनिवेदयामि। मयि विश्वस्य भवन्तः आहूतवन्तः। मम वचनानि रुचिकराणि वा न वा इति अहं न जानामि। अहं यत् जानामि तदेव भवतां कृते उक्तवान् अस्मि। अतः यदि गुणाः सन्ति स्वीकुर्वन्तु, यदि गुणाः न सन्ति अतः पुनः भवन्तः स्वयं प्रयत्नं कुर्वन्तु, नूतन उपायान् अन्विषन्तु। तत्र भवन्तः विजयिनः भूत्वा तान् उपायान् अन्येभ्यः 10 जनेभ्यः वदन्तु। बहुभ्यः उपकाराय भवति। अतः अहं यान् उपायान् ज्ञातवान् तान् भवतां कृते भवतां पुरतः स्थापितवान्। सर्वेभ्यः नमस्काराः, धन्यवादाः। धन्यवादाः नन्दनभट्टमहोदयः। भवतां वचनेन वयं सर्वे प्रेरिताः। वयं सर्वे भवद्दर्शित उपायान् मनसि निधाय अभ्यासम् अवश्यं कुर्मः। अधिकारं दार्ढ्यं च प्राप्नुमः। गुरुकृपया अधिकारं दार्ढ्यं च प्राप्नुमः। स्वप्रयत्नेन च प्राप्नुमः। अनन्तानन्त धन्यवादाः। अतीव मधुराणि वचनानि आसन्। अनन्तानन्त धन्यवादाः। इदानीं तत्र असेस्मेंट विषये, कोर्स असेस्मेंट विषये किञ्चित् 5 निमेषम् उक्त्वा अग्रे सरामः। सर्वेभ्यः अवगमनार्थं किञ्चित् आङ्ग्लभाषया वदामि।
So there will be an assessment for the Shabda Rupas and Dhatu Rupas. Tad share karomi. There will be an assessment for the Shabda Rupas and Dhatu Rupas. The type of assessment that we are planning is a oral assessment and a multiple choice computer based test. So परीक्षा द्वयं भविष्यति. मौखिक परीक्षा एका, द्वितीय परीक्षा तु तत्र संगणकद्वारा बहुविकल्पीय प्रश्नाः भवन्ति. तद्वारा परीक्षा लेखनम् इत्युक्ते मल्टिपल चॉइस सेलेक्ट तत्र चयनं विकल्पानां चयनं शुद्धविकल्पानां चयनं भविष्यति. अनन्तरं कदा भविष्यति इति अग्रे आगच्छति. तत्र प्रमाणपत्रं यदि आवश्यकं तर्हि अस्माभिः उभयविध परीक्षा पद्धति मध्ये अपि परीक्षा स्वीकर्तव्या भवति. So taking both type of assessments is compulsory for certification. तत्र मौखिकं करिष्यामि अहं न तत्र मल्टिपल चॉइस न करोमि, मल्टिपल चॉइस करिष्यामि मौखिकं न करोमि इति वक्तुं न शक्यते. So both the assessments is compulsory for the certification. If you don't want the certificate and if you don't want to stress yourself with an assessment, you need not take the assessment. This assessment is purely voluntary. Now assessment is both for live attendees and those who are following the course through the recordings. So केचन कक्षां प्रति नागच्छन्ति परन्तु रेकार्डिंग शृण्वन्ति. ते अपि ते रिजिस्टर् कृतवन्तः, पञ्जीकरणं कृतवन्तः इति कारणात् ते अपि तत्र असेस्मेंट मध्ये आगन्तुं शक्नुवन्ति. पाठ्यक्रमः पाठ्यांशः कः इत्युक्ते किरण भट्ट महोदयेन तत्र ये शब्दाः पाठिताः, ये धातवः पाठिताः, ते सर्वे अत्र पाठ्यक्रमेषु अन्तर्भवन्ति. So the portions for the assessment include all the shabdas and dhatus taught in the course by Shri Kiran Bhatt. So details assessment details अस्ति. तत्र assessment इत्युक्ते परीक्षा भागस्वीकरणाय अस्माभिः किं करणीयं, रजिस्ट्रेशन् करणीयम्. एकः मेल् आगच्छति, तन्मध्ये रजिस्ट्रेशन् करणीयम्. एतद् कोर्स पेज मध्ये अपि वयं स्थापयामः. यदि कोऽपि मेल् न प्राप्नोति तर्हि सोमवासरानन्तरं कोर्स पेज मध्ये भवन्तः पश्यन्ति चेत् एतद् डाक्युमेंट तत्र भवति. तत्र क्लिक् कुर्वन्ति चेत् यू कैन रजिस्टर फॉर द ऑनलाइन असेसमेंट. सो लेखन परीक्षा कथं भविष्यति? मल्टिपल चॉइस असेसमेंट इत्युक्ते कंप्यूटर बेस्ड. तत्र 60 प्रश्नाः भवन्ति. तद् 25 मे तत्र कक्षा समये एव, ट्यूस्डे थर्स्डेस् कक्षा समये एव 25 and 27 परीक्षा भविष्यति. 6:00 8:00 मल्टिपल चॉइस परीक्षा. लिंक तस्मिन् दिने वा पूर्वदिने वा आगच्छति. तत्र मौखिक परीक्षा 27th मे भविष्यति, गुरुवासरे 6 to 9 PM. प्रायः तत्र निर्णायकाः उत पृच्छकाः बहवः भवन्ति, इत्युक्ते 5 निर्णायकाः वा भवन्ति. तर्हि शीघ्रमेव समापयितुं शक्यते. 6 to 9 इति केवलं स्लाट् दत्तवन्तः, प्रायः शीघ्रमेव समाप्यते. सो अत्र किं भविष्यति? यथा इदानीं किरण भट्ट महोदयेन पृष्टम्, एकं शब्दं वदतु, एकं धातुरूपाणि कृपया वदतु इति यथा उक्तं, तथैव तस्मिन् दिने अपि तत्र अध्यापकः तत्र शब्दरूपम् एकं, धातुरूपम् एकं, धातुरूपद्वयं प्रष्टुं शक्नोति. तत् मौखिकरीत्या इत्युक्ते मेमरी. इट इज नॉट पारायणं किमपि न कर्तव्यं, पुस्तकं दृष्ट्वा न वक्तव्यं, स्क्रीन दृष्ट्वा न वक्तव्यं. and judges can ask the portions from the entire portions have to be studied. So I can ask Rajan Shabda, please tell Rajan Shabda, please tell Bhu Dhatu Lat Lakara. एवं तत्र अस्माभिः प्रष्टुं शक्यते. तद् अवश्यं वक्तव्यं. तादृश परीक्षा एव भविष्यति. तत्र पुस्तके ये धातवः सन्ति, पुस्तके ये शब्दाः सन्ति, ते एव पृच्छन्ते. अतः from the portions taught, whatever has been taught in the class, only those will be asked.
So we can ask 2 shabdas to one person, 1 shabda, sometimes 3 shabdas, depending on the time and the way you tell. We can ask more also, but up to a maximum of 5 to 7 minutes per participant we will be spending for the test. And parameters for evaluation, tatra vyakarana shuddhata, ucharana shuddhata, anantaram smaranam, tadeva atra drish, tatra evaluation parameter tadeva bhavati. Video camera avashyam we should switch on during the oral assessment, because we have to know whether you are telling it from memory or you are seeing the book and telling. And the oral assessment will be through Zoom, and Zoom link will be sent on 26th. Etadeva pariksha niyamaha. Etad tatra tablet results tablet krutva asmabhiः स्थाप्यते. Anantaram pramanapatram cha vitiyate. प्रश्नाः सन्ति चेत् अनन्तरं प्रष्टुं शक्नुमः. एतद्विषये प्रश्नाः सन्ति चेत् support@vyomalabs.in, sanskrit from home @vyomalabs.in email मध्ये प्रष्टुं शक्यते. This entire document will be put on the course page, and it will also be sent by a mail on Monday. तत्र सोमवासरे एतद् आगच्छति, मेल मध्ये आगच्छति. शब्दरूपस्य 1 to 5 level asti. 1 to 5 levels will not be there. 1 to 3 levels only will be there. And as per the book, whatever is taught in the class, that is what will be asked. Okay. Idanim agre sramaha. कार्यक्रमस्य अग्रिमभागः अस्ति. तत्र प्रतिस्पन्दस्वीकारः इत्युक्ते भवतां प्रतिस्पन्दः कथम् आसीत् इत्यादि. प्रथमं तत्र किं कुर्मः, तत्र मुख्य अतिथिं धन्यवादनिरूपणं कृत्वा मुख्य अतिथिं सम्प्रेष्य एकनिमिषम् अपील प्रेजेंटेशन इदानीम् एकं कार्यं कुर्मः. इदानीं किरण भट्ट महोदयं प्रार्थये. तत्र अपील प्रेजेंटेशन इत्युक्ते व्योम संस्था विषये किञ्चित् उक्त्वा अग्रे सरामः. हरि ओम्. नमस्कारः. सर्वेभ्यः मम नमस्कारः. वयं व्योमा संस्कृत पाठशाला द्वारा शब्दानाम् एवमेव धातूनां रूपाणां विषये वयं पठितवन्तः. इतः परं वयं किं कुर्मः नाम अद्य कक्षा अस्माकं समाप्ता. अग्रे वयं किं कुर्मः, प्रतिदिनं तु शब्दानाम् एवमेव धातूनां पाठस्तु न भविष्यति. तर्हि वयम् अग्रे किं कुर्मः इति चेत् अत्र उपायाः सन्ति, विकल्पाः सन्ति अस्माकं पुरतः. एकमस्ति प्रतिदिनं वयम् अध्ययनं कुर्मः, नास्ति चेत् व्योमा पाठशाला द्वारा पुनः पुनः वयं पठितुं शक्नुमः. तर्हि कथं पठितुं शक्नुमः नाम व्योमा संस्कृत पाठशालायाः बहूनि पुस्तकानि सन्ति. एवमेव व्योमा संस्कृत पाठशालायाम् एतेषाम् एव बहु वीडियोस् सन्ति, एवमेव फ्री कोर्सेस् सन्ति. तेन द्वारा वयं पठितुं शक्नुमः. तर्हि किं किं सन्ति, व्योमा संस्कृत पाठशाला किं कार्यं करोति, एतस्याः कार्यवैखरी का अस्ति इति वयम् इदानीं किञ्चित् ज्ञास्यामः. सेल्फ लर्निंग मल्टीमीडिया प्रोडक्ट्स इति अस्ति. नाम 18 प्रोडक्ट्स सन्ति अस्माकं. नाम सेल्फ लर्निंग इति वदामः, स्वाध्यायः इति वयं वदामः. तादृशानि उपकरणानि अस्माकं व्योमा संस्कृत पाठशालायाम् अस्ति. तेन द्वारा भवन्तः संस्कृतस्य अध्ययनं कर्तुं शक्नुवन्ति. एवमेव फ्री कोर्सेस् सन्ति अस्माकं.
215+ कोर्सस् सन्ति मुक्तरूपेण वयं पठितुं शक्नुमः। उदाहरणार्थं साहित्यस्य वा भवतु, व्याकरणस्य वा भवतु, एवं न्यायशास्त्रस्य वा भवतु, भगवद्गीतां वा भवतु, एवं बहुप्रकारकाः कोर्सस् अस्माकं समीपे सन्ति। कति कोर्सस् सन्ति तर्हि नाम 215+ सन्ति। तर्हि धनं स्वीकुर्मः वा कोर्स् कृते चेत् न, वयं मुक्तरूपेण भवतां कृते वयं पाठयामः। तादृशाः अपि कोर्स् अस्माकं ह्योमा संस्कृतपाठशालायाम् अस्ति। एवमेव न केवलं एतत् सेल्फ् लर्निङ्ग् किट् तावदेव न, अस्माकं मोबैल् एप्स् अपि सन्ति। भवतां समीपे यदि एंड्रॉइड वा स्यात्, नास्ति चेत् iOS वा स्यात्, तत्रापि भवन्तः ऐप् इत्यादिकं भवन्तः डौन्लोड् कृत्वा अपि पठितुं शक्नुवन्ति। तत्रापि अभ्यासं भवन्तः कर्तुं शक्नुवन्ति। एवमेव संस्कृत ह्योमा पाठशालायाः वेब्सैट् मध्ये, नास्ति यूट्यूब् मध्ये, यूट्यूब् चैनल मध्ये 2200+ वीडियोस् सन्ति। तद्दृष्ट्वा अपि भवन्तः पठितुं शक्नुवन्ति। उदाहरणार्थं वयम् इदानीं शब्दधातून् पठितवन्तः, एतस्य तत्र सम्पूर्ण रेकार्डेड् क्लास् तत्र प्राप्यते। तेन भवन्तः पुनः पुनः पठितुं शक्नुवन्ति। एवमेव न केवलं शब्दधातूनां विषये अहं वदन् अस्मि, एवं भगवद्गीतायाः विषये वा भवतु, व्याकरणस्य कृदन्तानां विषये वा भवतु, तद्धितानां विषये वा भवतु, लघुसिद्धान्तकौमुद्याः वा विषये भवतु, एवमेव श्लोकानां विषये, संस्कृतसम्भाषणस्य विषये, एवं बहूनां विषये तत्र वीडियोस् सन्ति। तद् दृष्ट्वा वयं संस्कृतस्य अध्ययनं कर्तुं शक्नुमः। एवमेव इतोपि बहवः तत्र उपायाः सन्ति संस्कृतस्य अध्ययनार्थम् अस्माकं ह्योमा संस्कृतपाठशालायाम्। एवमेव CDs सन्ति, पेन्ड्रैव्स् सन्ति, एवमेव बहु उपकरणानि सन्ति। तानि वयं स्वीकृत्य संस्कृतं पठितुं शक्नुमः। तर्हि अहमद्य एकम् उत्तमं विषयं ज्ञातवान्। एनं विषयं वयं यदा अन्यं प्रति वयं वदामः, तदा एषः विषयः सर्वत्र प्रसरितः भवति। सम्पूर्ण भारते वा भवतु, सम्पूर्ण विश्वे वा भवतु, एषः विषयः प्रसारणीयः। तर्हि एनं विषयं कः प्रसारयति? तस्य उत्तरदायित्वम् अस्माकम् अस्ति। वयम् अत्र मासद्वयं यावत् व्योमा संस्कृतपाठशालायां पठितवन्तः। अस्माकम् आद्यं कर्तव्यं भवति व्योमा संस्कृतपाठशालायाः यानि उपकरणानि सन्ति, नास्ति चेत् यः पाठ्यक्रमः अस्ति तस्य विषये वयम् अन्यान् वदामः। तेन किं भवति? अहमपि उपकृतः भवामि, अन्यः अपि उपकृतः भवति। नाम सोपि संस्कृतं पठति, एवमेव संस्कृतस्य प्रसारः सर्वत्र भवति, संस्कृतभाषा सर्वत्र प्रसारिता भवति। एतत्तु वयम् उपविश्य एव कर्तुं शक्नुमः। अतः भवत्सु अस्माकं प्रार्थना अस्ति, व्योमा संस्कृतपाठशालायाः विषये वा भवतु, अस्माकं प्रोडक्ट् विषये वा भवतु, कोर्सस् विषये वा भवतु, वीडियोस् विषये वा भवतु, अन्यान् अपि वयं सूचयामः। तेन किं भवति? सोपि संस्कृतं पठति। एकोऽहं बहुस्याम इति वयं वदामः। अहम् एकः एव कोर्स् प्रति आगच्छामि, पुनश्च अनन्तरं वयं सर्वेपि, नाम अन्यान् अपि अहं योजयामि इत्यनुगुणं वयम् अन्यान् अपि अस्मिन् क्षेत्रे, अस्मिन् यज्ञे, नास्ति चेत् अस्मिन् कर्मणि वयं योजयामः। अन्ये अपि तत्र उपकृताः भवन्ति। तर्हि अहम् इदानीं व्योमा संस्कृतपाठशालायां मासद्वयम् अहं शब्दधातुरूपाणां विषये पठितवान्। अहम् इदानीम् इच्छामि व्योमा संस्कृतपाठशालायाः कृते किञ्चित् अहं साहाय्यं कर्तुम् इच्छामि। तर्हि कीदृशं साहाय्यं कर्तुम् अहं शक्नोमि इति यदि भवतां मनसि संशयः अस्ति चेत् तत्र बहुप्रकारकाः उपायाः सन्ति, मार्गाः सन्ति। अधुना भवत्सु ये अत्र पठितवन्तः ते प्रतिदिनं केवलम् एकस्मिन् दिने 30 निमिषाः यावत् भवन्तः एतस्य एव प्राक्टीस् कुर्वन्ति, नाम अभ्यासं कुर्वन्तु। तेनापि साहाय्यं भवति अस्माकं। तर्हि कथं साहाय्यं भवति? नाम अद्य भवान् सम्यक् शब्दानां धातूनां सम्यक् भवान् अभ्यासं कृतवान्, अग्रिमे काले भवानेव आगत्य व्योमा जनान् पृष्ट्वा भवानेव पाठयितुं शक्नोति। नास्ति चेत् भवान् अन्यत्र गत्वा पाठयतु। सः पृच्छति, अरे भोः, भवान् एतावत् सुन्दरं पाठयति, कुत्र भवान् अध्ययनं कृतवान्?
तदा भवान् वदति ह्योमा संस्कृतपाठशालायाम् अहम् अध्ययनं कृतवान्, अतः सोऽपि अत्र आगत्य पठति। एवं वयं प्रतिदिनं केवलं 30 निमिषान् यावत् वयम् एतस्य कृते यद्वयं पठितवन्तः तस्य कृते समयं दद्मः चेदपि अस्माकं कृते भवन्तः साहाय्यं कृतवन्तः इव भवति। तर्हि द्वितीयः मार्गः कः अस्ति? अहं शब्दरूपान् पठितवान्। यदि अहम् एकः एव पठामि चेत् अलं वा? अन्यैः न पठनीयं वा? न, अन्यान् अपि वयं पाठयामः। यद् अहं पठामि तद् अहम् अन्यं पाठयामि। तेन किं भवति? मम ज्ञानमेव वर्धितं भवति। यथा कूपात् वयं जलं निष्कासयामः, कूपे जलं रिक्तं भवति वा? नास्ति, इतोपि वर्धते जलं। तथैव यद् अहं जानामि तदेव अहम् अन्यं पाठयामि चेत् मम ज्ञानम् इतोपि वर्धितं भवति। एवमेव अहम् एकः अत्र पठितवान्, तदनन्तरम् अहं न्यूनातिन्यूनम् एट्लीस्ट् 3 स्टूडेण्ट् नाम छात्रत्रयम् अहं यदि पाठयामि तेन अपि अस्माकं नाम भवन्तः अस्मभ्यं साहाय्यं कृतवन्तः इव भवति। तदनन्तरम् इतोपि अहं किं कर्तुम् इच्छामि नाम यदा भवन्तः पठितवन्तः अत्र ह्योमा संस्कृतपाठशालायां भवन्तः संस्कृतस्य अध्ययनं कृतवन्तः उत शब्दानां धातूनां विषये भवन्तः पठितवन्तः, इदानीं भवान् किञ्चित् संस्कृतेन वक्तुं शक्नोति, भवतः मनसि इच्छा अस्ति अहमपि भवतां कृते किञ्चित् सहायं करोमि, अहं वालण्टियर् रूपेण आगन्तुम् इच्छामि इति यदि भवतां मनसि अस्ति तर्हि कृपया अस्माकं सम्पर्कं कुर्वन्तु। ह्योमा संस्कृतपाठशालायाः कृते भवन्तः मेल् कुर्वन्तु, नास्ति चेत् तैः सह सम्पर्कं कुर्वन्तु, अस्माभिः सह भवन्तः सम्पर्कं कुर्वन्तु, तदा भवन्तः अपि अत्र आगत्य सहायं कर्तुं शक्नुवन्ति। कीदृशं सहायं कर्तुं शक्नोति? नाम लघु लघु सहायं। यथा रामः सेतुनिर्माणं कुर्वन् आसीत्, तत्र एकः एव चिक्रोडः तत्र सहायं कृतवान्। सः चिक्रोडः किम् अधिकं कर्तुं शक्नोति? किन्तु तदपि सहायमेव किल। तथैव अस्मिन् कर्मणि, अस्मिन् यज्ञे, संस्कृतप्रसारस्य संस्कृतप्रचारस्य यज्ञे भवन्तः चिक्रोडाः भूत्वा अस्मभ्यं भवन्तः सहायं कुर्वन्तु यदि भवन्तः इच्छन्ति चेत्। एवं भवन्तः अस्माकं कृते सहायं कर्तुं शक्नुवन्ति। एवम् इतोपि किं कर्तुं शक्नुवन्ति नाम अधुना ह्योमा संस्कृतपाठशालाद्वारा वयं फ्री कोर्सस् चालयामः। कुत्रापि वयं धनं न स्वीकुर्मः, छात्रात् वयं धनं न स्वीकुर्मः। पुस्तकानां कृते वयं न्यूनातिन्यूनं 500 रूप्यकाणि तथा वयं यावत् मूल्यं भवति तावत् मूल्यं स्वीकुर्मः। किन्तु अस्माकं कृते किमपि अन्यस्मात् नाम अधुना अन्याः वा संस्था वा भवतु ततः अस्मभ्यं धनं न आयाति। अतः किम् अधुना कोऽपि भवत्सु कोऽपि इच्छति अहं किञ्चित् धनसहायं करोमि, अहम् अत्र पठितवान्, अहम् इतः संस्कृतपाठशालाद्वारा अहं ह्योमा संस्कृतपाठशालाद्वारा किञ्चित् ज्ञानं प्राप्तवान्, अतः तेभ्यः किञ्चित् अहं डोनेशन् दातुम् इच्छामि, किञ्चित् धनसहायं कर्तुम् इच्छामि, तादृशाः भवत्सु सन्ति चेदपि कृपया अस्माकं सम्पर्कं कुर्वन्तु। भवन्तः डोनेशन् अपि दातुं शक्नुवन्ति। तेन वयम् अस्माकं शिक्षकेभ्यः नाम अत्र अस्माकं कार्यकर्तारः सन्ति, 20 कार्यकर्तारः सन्ति, तेभ्यः वयं किञ्चित् धनसहायं कर्तुं शक्नुमः। नाम प्रतिमासं तेभ्यः तु अस्माभिः वेतनं तु देयमेव, तर्हि तथा तद् दातुं कुतः धनम् आयाति नाम भवत्सदृशाः करणसदृशाः भवन्तः यदि दानं कुर्वन्ति, डोनेशन् कुर्वन्ति, तेन धनेन वयम् अस्माकं संस्थां चालयितुं शक्नुमः, अस्माकं कार्यकर्तॄणां कृते वयं धनं दातुं शक्नुमः। अतः भवत्सु अस्माकं प्रार्थना अस्ति, यः कोऽपि भवत्सु धनसहायं कर्तुम् इच्छति कृपया अस्माकं सम्पर्कं कुर्वन्तु। अस्माकं मेल् ID इत्यादिकम् अस्माकं वेब्सैट् विषये भवन्तः जानन्ति एव, कृपया सम्पर्कं कुर्वन्तु। तर्हि अस्माकं अत्र किम् अस्ति, कोर्सस् एवं सन्ति, बहु प्रकारकाः अत्र पाठ्यक्रमाः सन्ति। अस्माकं प्रोडक्ट् भवन्तः स्वीकृत्य अपि भवन्तः अस्मभ्यं सहायं कर्तुं शक्नुवन्ति, धनसहायं कर्तुं शक्नुवन्ति। एवमेव भवन्तः वालण्टियर् रूपेण आगत्य अस्मभ्यं सहायं कर्तुं भवन्तः शक्नुवन्ति। एवमेव
अग्रे अस्माकम् एवमेव बहूनि कार्याणि सन्ति अस्माकं, नाम ह्योमा संस्कृतपाठशालातः वयं बहुत्र एतत् कुर्मः। यदि भवन्तः डोनेशन् दातुं शक्नुवन्ति चेत् एवं गत्वा भवन्तः कर्तुं शक्नुवन्ति। संस्कृत फ्रॉम home.in गत्वा तत्र क्लिक डोनेशन् इति एकं नाम डोनेट् इति एकं भवति, तत्र गत्वा भवन्तः नुदन्ति चेत् ततः भवन्तः धनसमर्पणं कर्तुं शक्नुवन्ति। भवन्तः नेफ्ट् द्वारा प्रेषयितुं शक्नुवन्ति, RTGS द्वारा प्रेषयितुं शक्नुवन्ति, ऑनलाइन ट्रान्साक्शन् कर्तुं शक्नुवन्ति। तेषां सर्वेषां विवरणम् अत्र अस्ति। भवन्तः एतत् सर्वं विवरणं स्वीकृत्य भवन्तः नाम तत्र अकौण्ट् विषये सर्वप्रकारकाः अत्र प्रकारकानि विवरणानि अत्र सन्ति। तेन भवन्तः डोनेशन् वा भवतु सहायं कर्तुं शक्नुवन्ति। भवत्सु अस्माकं प्रार्थना अस्ति, भवन्तः यदि धनसहायं कुर्वन्ति तेन वयम् इदानीं कीदृशं पाठ्यक्रमं वयं भवतां कृते दत्तवन्तः तस्य अपेक्षया इतोपि उत्कृष्टम् इतोपि दशाधिकान् पाठ्यक्रमान् वयं भवतां कृते दातुं वयं शक्नुमः। अतः भवतां साहाय्यम् अस्मभ्यम् आवश्यकम् अस्ति। प्रायशः भवन्तः सर्वेपि अस्माकं संस्थां चालयितुम् एवमेव संस्कृतस्य प्रसाराय संस्कृतस्य प्रचाराय भवन्तः सर्वेपि साहाय्यं कुर्वन्ति इति वयं भावयामः। तर्हि भवन्तः एतावत्तेव यच्छन्तु इति नास्ति। यथा चिक्रोडः सहायं कृतवान् तथैव भवतां सहायं यदि चिक्रोडवत् लघु सहायं कुर्वन्ति चेदपि तत् सहायम् एव भवति। अतः भवत्सु अस्माकं प्रार्थना अस्ति, भवन्तः अस्माकं कृते सहायं कुर्वन्तु, एवमेव अस्माकं प्रोडक्ट् यदस्ति तद् सर्वत्र प्रेषयन्तु, नाम सर्वेषां कृते प्रेषयन्तु। अस्माकं प्रोडक्ट् विषये अन्यान् अपि वदन्तु। कुतः नाम संस्कृतस्य प्रचारः अस्माकम् उत्तरदायित्वम् अस्ति। संस्कृतस्य रक्षणम् अस्माकं प्रत्येकस्य भारतीयस्य तद् उत्तरदायित्वम् अस्ति। अतः वयं सर्वेपि संस्कृतस्य प्रचारं कुर्मः। अस्माकं सोशल मीडिया मध्ये अपि अस्माकं यूट्यूब अस्ति, फेसबुक पेज अस्ति, इंस्टाग्राम अस्ति, एवमेव ट्विटर अस्ति। सर्वत्र अस्माकं नाम किम् अस्ति कार्यम् इत्यादिकं चलति। तेन भवन्तः अस्मभ्यं सपोर्ट कर्तुं शक्नुवन्ति। यदि भवन्तः इतोपि किमपि वक्तुं नास्ति चेत् किमपि धनसहायं कर्तुं शक्नुवन्ति चेत् अत्र दूरवाणीम् अपि कर्तुं शक्नुवन्ति। वेङ्कटसुब्रह्मण्य महोदयस्य सम्पर्कम् अपि कर्तुं भवन्तः शक्नुवन्ति। अतः भवन्तः सर्वेपि अस्मभ्यं सहायं कुर्वन्ति इति वयं भावयामः। सर्वेभ्यः धन्यवादः। भवन्तः अस्माकम् अत्र ह्योमा संस्कृतपाठशालायाः चयनं कृत्वा भवन्तः संस्कृतस्य अध्ययनं कुर्वन्तः सन्ति। अतः वयं भवतां कृते धन्यवादान् समर्पयामः। किरण भट्ट महोदयाय धन्यवादः। इदानीं लोकप्रार्थनां कृत्वा कार्यक्रमस्य समापनं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। लोकाः समस्ताः सुखिनो भवन्तु। एतदनन्तरम् इदानीं वीडियो टेस्टिमोनियल्स् ये केपि किञ्चित् कार्यक्रमस्य तत्र कोर्स् विषये किमपि वक्तुम् इच्छन्ति, किमपि फीडबैक दातुम् इच्छन्ति, you can stay back and give us the testimonial. You can give your opinions, suggestions. So Vasudha will be the host who will take care of this session. She will be making you all panelists and will enable the video so that you can give your feedback. That when you give the feedback, please note that please be limited. Don't give a speech. Please give a limited feedback of 30 seconds, maximum of 1 minute. Please keep your feedback to limited to that time. Vasudha, कृपया Vasudha Bhagini. So people who want to give feedback, please raise your hands. Tatra
कार्यक्रम तत्र कोर्स विषये किमपि वक्तुम् इच्छन्ति चेत् कृपया हस्तं प्रसारयन्तु। तदनुगुणं Vasudha, you can make them a panelist. Ask them to you start the video for them. Ask them to start the video. They will start the video. They will give the feedback. Meanwhile, you can bring the next person inside, and after this person finish, you can enable the other person and send this person back to the attendee. Like that, you can do. Please manage this properly. Aham Vijaya Hetirajan Asmi Atra. See, for speaking and give any information, for 5 minutes we are getting so many disturbances in speech. But this Kiran Bhatt Mahodaya has given 1.5 hours continuously without any interruption. Hats up to him. Thank you so much. धन्यवादः भगिनी. Hello. So I would like to thank you, Vyoma Sanskrit, and the teacher for the course. It was my first course all in Sanskrit. So thank you, teacher. I am not able to share properly in Sanskrit yet, but I'm very glad that I was able to understand a lot, and the methodology was just crystal clear. So I learned a lot, and I'm very grateful for your work. I already bought some products in Vyoma Sanskrit, and I'm interested to follow studies. So thank you a lot for receiving me. Thank you, sir. So that's my feedback. You should continue, and I will gradually expand here in Brazil. I don't know if you have any Brazilian students, but I'm very happy. Thank you a lot. Thank you. Dhanyavadaha. Dhanyavadaha. नमस्कारः, मम नाम प्रज्ञा. अहं व्योमा संस्कृतपाठशालायां शब्दधातुरूप कक्ष्यां श्रुतवती. अहं पूर्वं केवलम् अजन्तशब्दाः एव ज्ञातवती, किन्तु मयि एकः संशयः अस्ति इति कथम् अहं हलन्तशब्दाः जानामि इति. शब्दधातुरूप परिचय कक्षा श्रुत्वा अहम् अभ्यासं कर्तुं प्रारम्भं कृतवती. अधुना अहं बहवः शब्दाः जानामि. व्योमा संस्कृतपाठशालायै मम धन्यवादाः. गुरवे मम प्रत्येक धन्यवादाः. अहम् अधुना बहवः शब्दाः जानामि. एताः कक्ष्यायाः कारणात् धन्यवादाः. धन्यवादः. Namaste. I'm Gomati. First of all, I want to speak in English because my feelings I can say only in English. This Shabdarupa, it started earlier, 1 month earlier. It has been going every Tuesday and Thursday. We wait for the classes, and I really thank Kiran sir
for bringing out all the nuances and taking so much pain in teaching us. So we have learned a lot, especially the Halanta Shabda, which seemed very difficult to us, has become easy now, and all the Dhatu Rupas. And I personally would like to thank Vyoma for supporting us, supporting the cause of Sanskritam, and the books we have bought, the Dhatu Rupa and Shabda Rupa. They're very nice. So please release some more books for Sanskritam. We're all eager to learn under your platform. Thank you. Thank you to Vyoma and thank you, Kiran sir. Thank you. Dhanyavadaha. Dhanyavadaha. Ram Mahodaya. I will speak in English. Are you able to hear me? Yeah. Yeah. We are able. It was a very, very useful and inspiring course, very highly methodical for a age of 60 plus. If somebody could learn like this, it is really a wonderful thing that the Vyoma lab has done. We had a thoroughly dedicated teacher in you, Mr. Kiran Bhatt. And thank you, Vyoma, for giving us all this opportunity. We look forward to more such opportunities. Thank you. Dhanyavadaha. Dhanyavadaha. Can you hear me? Yes, sir. Yeah, Kiran Bhatt Mahodaya, thank you very much for teaching us this course. And I apologize for speaking in English. I am not fluent yet in Sanskrit. I want to thank Vyoma School also for bringing these courses to us. You have been a wonderful teacher. You were very patient with all our questions. And thank you very much for teaching us this course. I look forward to more courses from you in the future. Thank you. Dhanyavadaha. Namaste, Mahodaya. Namaste. I have no words actually. Please excuse me for talking in English because I'm not so familiar in Sanskrit. Yeah. Really, I have no words to thank, talk about Kiran Mahodaya, a very dedicated teacher. Every Tuesday and Thursday, we just wait for this 6 o'clock time. Just for taking one Shabda or one Akala, we take water, we pause. Without any pause, continuously for 1.5 hours, going on teaching us the Akalas and Shabdas. It is something very great. Hats off to Kiran Mahodaya. Especially he has, even the Vyoma lab, I would like to thank you for encouraging us to study more and more, the youngsters also. And mainly I thank Kiran Mahodaya for his dedication and making us, cultivating an interest in us, inculcating an interest in us to study more and more. Hats off to you, sir. And we always need your blessings to continue with Sanskrit. Thank you. Dhanyavada. Dhanyavadaha. Ravanaji, unmute, please. Okay. Is it okay now? Yeah. Namaste, Kiran Mahoday. Aham bhavatah shishya asti. Pratidinam bhavat abhyasam karomi. Aham sanskritam vaktum ichhami. Atah eva पाठ्यक्रमम् आरम्भं कृतवती यदा वयं वदामः तत्र विभक्तीनां प्रयोगः अति आवश्यकम् एतद्दृष्ट्या अहं प्रतिदिनं प्रातःकाले उत्थित्वा रटनं
कृत्वा रटनम् इत्युक्ते पठामि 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 इति उक्तम् एण्ड् भवतः यदा किञ्चित् शनैः वदति चेत् मम कृते आरम्भं भवति अहं तत् शीघ्रं न कर्तुं शक्नोमि द्वितीयः अस्ति यत् भवतः शब्दस्य अर्थः प्रथमं वक्तव्यम् आरम्भं कृतवान् तदा शब्दस्य विभक्ति सहितं अर्थमपि मनसि आगच्छति तत् सुविधा भवति अहं व्याकरणं पठामि तत्र अपि विभक्ति प्रयोगम् अति आवश्यकम् एण्ड् हलन्त शब्दाम् अहं मनसि किञ्चित् अस्ति प्रथमं न अहम् अधिकं जानामि समानता अपि विभक्ति मुख्यमहोदय उक्तवान् तथैव अहमपि करोमि धन्यवादः धन्यवादः नमो नमः किरण महोदय नमस्ते आपको मैं धन्यवाद देना चाहूंगी अहम बेसिक कोर्स कृतवती परंतु संस्कृते महती शब्दाः अस्ति अहम कथं कंठस्थीकरणं करोमि इति मम हृदये किंचित् दुविधा अस्ति परंतु अयं वर्गे आगत्य अयं समस्याः अपि दूरः जातः इदानीम् अहं पुस्तकं स्वीकुर्मः पुस्तकं स्वीकृत्य कंठस्थीकरणे किंचित् महती सारलित्या भवेत् अहं प्रयत्नं करोमि महोदय अहं महती संस्कृतं न जानामि परन्तु अहं निश्चयेन पठामि पाठयामि च अस्तु धन्यवादः महोदय धन्यवादः ज्योति महोदय ज्योति जी आं महोदय अहम् उक्तवती धन्यवादः भूरि भूरि धन्यवादः महोदय आमस्तु धन्यवादः एकनिमिषं महोदय नमस्कार महोदय नमस्ते नमस्कार महोदय नमस्ते अहं महालक्ष्मी आम् वसुधा जी एकनिमिषं तत्र गिरीश महोदयः अस्ति गुहान हरीश महोदय वदतु महोदय गुहान वदतु सः वदन्नस्ति प्रायशः वयं श्रोतुं न शक्नुमः महोदय भवतः ध्वनिः न आयाति
Mahalakshmi Bhagini. Yeah. Okay. Can you please accept the video? Can you share? Yeah. Namaskar Mahoday. Shubha Sayam. Shubha Sayam. Very happy. I'll talk in English only. It was a very, very extremely good class and learned lot of shabdas and lakaras, and looking forward to more classes from you. I will thank you and Vyoma Sanskrit Lab for giving us this opportunity to learn. Otherwise, we were very bad in this, but now because of you, we are learning something. So hats off to you, Kiran Bhatt sir, and also to Vyoma Sanskrit Lab. Thank you very much. Dhanyavadaha. Mahodaya. Gopal Krishna Mahodaya. Namaste. Namaste. Namaste, sir. Namaste. Namaskaraha. Ranji. Since I am not very fluent in talking in Sanskrit, allow me to talk in English, because I hail from Tamil Nadu. Though I am now presently in Canada, I hail from Tamil Nadu, where we are forced not to speak in either Hindi or any other language other than Tamil. Okay. That's a different issue. On my own interest, I am now 70. Okay. I have taken interest to learn. I am very grateful to you for your teaching, and I really appreciate. I am thankful to you. You are my guru. Though you are very much younger to me, my pronouns to you. But one request I would like to say, just I saw 2 dates of examination, self-assessment or assessment. Those dates I am not available. Can I have my assessment on some other day or the next session? Is it possible? You can send a mail regarding that. We will look into it, sir. Right, sir. Thank you. Thank you, sir. Dhanyavadaya. Dhanyavad. Vasudha ji. Sheetal Shah Bhagini. Sheetal ji. Sheetal ji. Yes, Mahodaya. Namaste. Namaste. My teacher, I am learning Sanskrit from so many teachers. One of my teachers said, memorize this Sabda Manjari. Okay. And I was thinking, how can I memorize all the book? And your class makes it so much easy for me to understand and remember the word. I didn't attend all the classes. I attended some classes on the YouTube only, and the last 2 classes. But it will be easier for me to memorize and remember. Thank you for your teaching like this, which makes easy and memorize for even 60 plus senior citizen also. Thank you so much for your efforts. Thank you. Dhanyavadaha. Dhanyavadaha.
I would like to thank Vyoma Samskrita Pathshala and Kiran Bhatt sir for giving this golden opportunity to me. And I would like to thank all the Vyoma team which gave me this wonderful opportunity to learn and to repeat after the Dhanyawada. देव महोदय कार्यं वसतु प्रायशः सर्वेषां समाप्तम् इति चिन्तयामः वेंकट महोदय So we need to thank the panelist Pragun and other panelists who helped Kiran Bhatt to conduct this class. Thank you very much. Also, on behalf of all the students here and on behalf of Vyoma Labs, extremely thankful to Kiran Bhatt Mahodaya for conducting this course. This is a very, very tough course in the sense you should have in order to teach this course, we should have extreme patience. Tatra titiksha, Vedante vadamaha titiksha iti. Titiksha bhavati chedeva shabdarupani, dhaturupani pathayitum shaknumaha. Tatra, and that patience with which he has taught and the way he has answered the questions. I was seeing some of the classes and the videos. Tremendous patience in answering the questions, and same questions will be asked by the same people, some different people at different points in time. The way he answered the question, the way he conducted the webinar, it is a very good example for all the teachers to understand how to teach. And the most important thing is Samskrita madhyamena patitam Kiran Bhatt Mahodayena mahan santoshaha jataha. Anantananta dhanyawadaha Kiran Bhatt Mahodaya etadrisha sundara kaksham bhavan chalitavan iti ativa anandam anubhutavan vayam sarve anubhutavantaha kripaya etadrisha kakshaha punah punah chalayatu asman ananda sagare nimajjayatu iti prarthaye. Please. अहं पूर्वमेव उक्तवान् यदा रामसेतोः निर्माणं कुर्वन् आसीत् तत्र एकः लघु चिक्रोडः सहायं कृतवान् तथैव अहमपि अस्मि भवतां संस्कृतस्य प्रचारे वा भवतु प्रसारे वा भवतु अहम् एकः लघु चिक्रोडः भवितुम् इच्छामि तावदेव महोदय भवान् चिक्रोडः नास्ति भवानेव सेनापतिः अस्ति तत्र भवानेव सेनापतिः अस्ति धन्यवादः कृते मदर्थं भवन्तः अवसरं कल्पितवन्तः अतः भवतां कृते तथैव व्योमा संस्कृत पाठशालायाः कृते मम धन्यवादाः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ तथैव नमामि प्रणमामि लोकाः समस्ताः सुखिनो भवन्तु thank you all for participating. Please wait for the mail which will come on Monday evening India time, which means for some people it will be Monday morning, for some people it will be Monday evening. Dhanyawadaha. Dhanyawadaha. So Vasudha Bhagini, you can end the webinar.